ଆଜ୍ଞା ଜୟ ଜଗନ୍ନାଥ ହରି ବୋଲ ହରି ହରି ବୋଲ ହରି ହରି ବୋଲ ହରି ବୋଲ ହରି ହରି ବୋଲ ହରି ହରି ବୋଲ ଓମ୍ ନମଃ ଭଗବତେ ବାସୁଦେବାୟ रचेतयति चेत् हरिः ॐ विषयतोर्जेत्वा वायवस्था देवो वस्तो वस्यात् बहुभिः गजामानस्यापसो हरि बोल हरि हरि बोल हरि हरि बोल विश्वकर्मास्ता विस्मधाया इन्द्रश्चतुवा भागस्तोमेना तानकमेमिशनो अभियज्ञो रक्षसुवा अग्ने आद्यताम् इदा महामन्त्रमुपयेमे रस्वास्तार्यो हरिष्टेषु यज्ञयाः अयनेयौ हवनावस्तु